श्री शिवरक्षा स्तोत्रम्। अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थम् शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्षां पठेन्नरः। गंगाधरं शिरः पातु फालमन्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः। श्रीकंठः पातु मे कंठं स्कंदो विश्वधुरंधरः। भुजो भुभार संहर्ता करो पातु पिनाकधृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिं व्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंगे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिव सायुज्यमाप्नुयात्। ग्रह भूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिव नामाभिरक्षणात्। अभयंकर नामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कंठे तस्यं वश्यं जगत्प्रियम्। इमां नारायणः स्वप्ने शिव रक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्षां पठेन्नरः। गंगाधरं शिरः पातु फालमन्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः। श्रीकंठः पातु मे कंठं स्कंदो विश्वधुरंधरः। भुजो भुभार संहर्ता करो पातु पिनाकधृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिं व्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंगे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिव सायुज्यमाप्नुयात्। ग्रह भूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिव नामाभिरक्षणात्। अभयंकर नामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कंठे तस्यं वश्यं जगत्प्रियम्। इमां नारायणः स्वप्ने शिव रक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्षां पठेन्नरः। गंगाधरं शिरः पातु फालमन्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः
मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भुभार संहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्थ शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्याम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिव सायुजमाप्नुयात् ग्रहभूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्कर नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्यं वश्यं जगत्प्रियम् इमां नारायणः स्वप्ने शिव रक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्ष्यां पठेन्नरः गङ्गाधरं शिरः पातु फालमन्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भुभार संहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्थ शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्याम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिव सायुजमाप्नुयात् ग्रहभूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्कर नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्यं वश्यं जगत्प्रियम् इमां नारायणः स्वप्ने शिव रक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्ष्यां पठेन्नरः गङ्गाधरं शिरः पातु फालमन्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भुभार संहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्थ शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां
रक्ष्याम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिव सायुजमाप्नुयात्। ग्रहभूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयंकर नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्यं वश्यं जगत्प्रियम्। इमां नारायणः स्वप्ने शिव रक्ष्यां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्ष्यां पठेन्नरः। गंगाधरं शिरः पातु फालमन्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भुभार संहर्ता करो पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिव सायुजमाप्नुयात्। ग्रहभूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयंकर नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्यं वश्यं जगत्प्रियम्। इमां नारायणः स्वप्ने शिव रक्ष्यां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्ष्यां पठेन्नरः। गंगाधरं शिरः पातु फालमन्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भुभार संहर्ता करो पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिव सायुजमाप्नुयात्। ग्रहभूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयंकर नामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कंठे तस्यं वश्यं जगत्प्रियम्। इमां नारायणः स्वप्ने शिव रक्ष्यां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं
पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्षां पठेन्नरः गंगाधरं शिरः पातु फालमन्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भुभार संहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्थ शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिव सायुजमाप्नुयात् ग्रहभूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्यं वश्यं जगत्प्रियम् इमां नारायणः स्वप्ने शिव रक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्षां पठेन्नरः गंगाधरं शिरः पातु फालमन्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भुभार संहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्थ शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिव सायुजमाप्नुयात् ग्रहभूत पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्यं वश्यं जगत्प्रियम् इमां नारायणः स्वप्ने शिव रक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिव रक्षां पठेन्नरः गंगाधरं शिरः पातु फालमन्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भुभार संहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्थ
शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिव सायुजमाप्नुयात् ग्रहभूतपिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्यं वश्यं जगत्प्रियम् इमां नारायणः स्वप्ने शिव रक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। इति श्री याज्ञवल्क्य प्रोक्तम् श्री शिवरक्षा स्तोत्रम् श्री शिवार्पणमस्तु। ओम श्री सांब सदाशिवाय नमः।